वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतवान्। अहं हैदराबाद नगरस्थ पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। इदानीं तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य द्वितीयः पाठः इदानीं प्रवर्तते। अस्य पाठस्य मुख्याः अंशाः एवं वर्तन्ते। उपोद्घातः। सत्येव हि भेदे सवर्णसंज्ञा इति पक्षे दोषः उद्भाव्यते, तद्वारणं च क्रियते। तुल्यास्य प्रयत्नम् इत्यत्र द्वन्द्वपक्षः नाश्रीयते। त्रिपदबहुव्रीहिः पूर्वतत्पुरुषगर्भ बहुव्रीहिः परतत्पुरुषगर्भ बहुव्रीहिश्च आश्रीयते। तस्य इति वचनम् आरब्धव्यं। तस्या वचनं वचनप्रामाण्यात् इति वार्तिकेन तस्येति वचनं नारब्धव्यमिति समाधानं। सम्बन्धिशब्दैर्वा तुल्यम् इति समाधानवार्तिकम्। ऋकारलुकारयोः सवर्णविधिः इति सवर्णसंज्ञावचनं। ऋति ऋवावचनं लुति लुवावचनम् इति वार्तिकाभ्यां निर्वाहः इति एकं समाधानं। किं पुनरत्र ज्यायः इति भाष्यं। सवर्णसंज्ञावचनमेव ज्यायः इति समाधानं। सवर्णसंज्ञायां दोषापादनं वारणं च एते विषयाः अस्मिन् पाठे प्रवर्तन्ते। इदानीम् अस्य पाठस्य उपोद्घातः मया दीयते। पूर्वस्मिन् पाठे अस्माभिः इदमुक्तं भेदाधिष्ठाना हि सवर्णसंज्ञा इति। सत्येव हि भेदे सवर्णसंज्ञावचनमिति अस्माभिः तदानीमुक्तम्। अतएव कैश्चित् बाह्यप्रयत्नैः भेदेपि सवर्णसंज्ञा भवति इति अस्माभिः उक्तम्। इदानीं तस्मिन् पक्षे दोषः दीयते। षकारछकारयोः सवर्णसंज्ञापादनं दोषः। तत्र यथा बाह्यप्रयत्नभेदेपि सवर्णसंज्ञा भवति इति अस्माभिः तदानीम् उक्तम्, एवं आभ्यन्तरप्रयत्नभेदेपि षकारछकारयोः सवर्णसंज्ञा इदानीम् आपाद्यते। तत्र उभयोरपि षकारछकारयोः स्थानसाम्यम् अस्ति। इचुयशानां तालु इति स्थानसाम्यम् अस्ति। अपि च बाह्यप्रयत्नसाम्यमप्यस्ति। तत्र बाह्यप्रयत्ननिरूपणावसरे इदमुक्तं खयां यमाः खयः खप्पौ विसर्गशर एव च इति। तत्र एते श्वासानुप्रदाना अघोषाश्च विवृण्वते कंठमन्येते घोषाः स्युः संवृता नादभागिनः इति तत्र बाह्यप्रयत्नसाम्यम् अस्ति, परन्तु आभ्यन्तरप्रयत्नसाम्यं तु नास्ति। तत्र षकारस्य कः आभ्यन्तरप्रयत्नः इति अस्माभिः आलोचनीयं। तत्र आभ्यन्तरप्रयत्ननिरूपणावसरे इदमुक्तं तत्र स्पृष्टं प्रयत्नं स्पर्शानां स्पृष्टप्रयत्नः उक्तः। तत्र छकारस्य स्पृष्टप्रयत्नः। अनन्तरं किमुक्तं विवृतमूष्मणां स्वराणां च इति विवृतप्रयत्नः उक्तः षकारस्य। एवञ्च सत्येव हि भेदे सवर्णसंज्ञावचनमिति पक्षे अनयोः षकारछकारयोः प्रयत्नभेदेपि अर्थात् आभ्यन्तरप्रयत्नभेदेपि कुतः सवर्णसंज्ञा न भवति इति प्रश्नः। तत्र समाधानतया तुल्यास्य प्रयत्नम् इत्यत्र द्वन्द्वपक्षः नाश्रीयते, किन्तु त्रिपदबहुव्रीहिः अथवा पूर्वतत्पुरुषघटितबहुव्रीहिः अथवा परतत्पुरुषघटितबहुव्रीहिः उच्यते इति समाधानतया दीयते। तत्र तस्मिन् पाठनिरूपणावसरे मया विवरणतया तत्र उच्यते। अनन्तरं
तस्या इति वार्तिकम् आरब्धव्यमिति कश्चन पूर्वपक्षः आगतः। तस्या वचनं वचनप्रामाण्यात् इति तस्येति न वक्तव्यम् इति समाधानतया उक्तम्। अन्य समाधानं सम्बन्धिशब्दैर्वा तुल्यम् इत्यपि समाधानम् उक्तम्। अनन्तरं ऋकारलुकारयोः सवर्णविधिः ऋकारलुकारयोः मितसावर्ण्यं वाच्यम् इति सिद्धान्तकौमुद्यामपि अस्माभिरुक्तं किल। महाभाष्येपि एवमारब्धं ऋकारलुकारयोः सवर्णविधिः इति वार्तिकम् आरब्धम्। तत्र एकः अवान्तरपूर्वपक्षः आगतः। ऋतिर्वावचनं लुतिर्वावचनम् इति वार्तिकद्वयेनैव निर्वाहो भवति किल, कुतः सावर्ण्यं वक्तव्यम् इति पूर्वपक्षः आगतः। तत्र इदं समाधानं दधि लुकारः इत्यत्र दीर्घवारणाय सवर्णसंज्ञावचनम् अर्थात् ऋकारलुकारयोः सवर्णसंज्ञावचनम् अवश्यं वक्तव्यम् इति समाधानतया उक्तम्। अनन्तरं ऋतिर्वावचनम् इति वार्तिके ऋति इत्यत्र ऋतः इति व्याख्यानात् न दोषः इत्यपि उक्तम्। एवञ्च अरुवर्णस्यैव अलुवर्णे परे दीर्घः विहितः अथवा अलुकारः विहितः इति कृत्वा दधि लुकारः इत्यत्र अरुवर्णस्य अभावात् न दोषः इत्याशयः। अनयोः मध्ये किं वा ज्यायः इत्युक्तौ एकेन सवर्णसंज्ञावचनेनैव लाघवं भवति, वार्तिकद्वयस्य आवश्यकता नास्ति इत्यपि तत्र उक्तम्। तदेव उक्तं वार्तिकद्वयं नारम्भणीयम् इति। अनन्तरं भाष्ये इदमुक्तम् अरुकारस्य लुकारस्य च रेफद्वयविशिष्टस्य लकारद्वयविशिष्टस्य च दीर्घस्य अच्त्वं वक्ष्यामि इति भाष्यं प्रवृत्तम्। वार्तिकद्वयारम्भेऽपि अवश्यम् अच्त्वं वक्तव्यमेव इति तेषाम् आशयः। किं पुनरत्र ज्यायः इति भाष्यम् अत्र अस्ति। सवर्णसंज्ञायाम् असत्यां यथा निर्वाहः सत्यामपि तथा निर्वाहः इति उक्तम्। दीर्घत्वं चैव हि सिद्धं भवति इत्यप्युक्तम्। ऋत्यकः वा सुप्यापिशलेः इत्यत्रापि प्रयोजनं प्रदर्शितम्। तत्र अरुकारलुकारयोः सवर्णसंज्ञायां प्रवृत्तायां ऋत्यकः इत्यत्र अरुवर्णे परे यथा ह्रस्वप्रकृतिभावौ भवतः एवं अलुवर्णे परेपि ह्रस्वप्रकृतिभावो भवतः इति आशयः। एवं वासुप्यापिशलेः इति तत्र अरुकारादौ धातौ परे यथा विकल्पेन वृद्धिः विहिता एवं अलुकारादौ धातौ परे अपि विकल्पेन वृद्धिः भवति। वासुपि आपिशलेः इति तत्र पुनः मया उच्यते तेन सूत्रेण या वैकल्पिकवृद्धिः अरुवर्णे परे भवति एवं अलुवर्णे परे अपि भवति। स्पष्टता तत्र तस्मिन् पाठनिरूपणे मया दीयते। एवं सवर्णसंज्ञायां सत्यां उरण्रपरः रसाभ्यां नोणः समानपदे इत्यत्र च कश्चन दोषः आपादितः। तत्र समाधानं च उच्यते। अस्मिन्नेव सन्दर्भे इदमप्युक्तं वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति। तुल्यास्य प्रयत्नं सवर्णमिति प्रथम पाठ्यांशनिरूपणावसरे अस्माभिः इदं ज्ञातं। भेदाधिष्ठाना हि सवर्णसंज्ञा सत्येव हि भेदे सवर्णसंज्ञा भवति इति अस्माभिः तदानीं स्वीकृतम्। इदानीं सति भेदे किञ्चित् समानमिति कृत्वा सवर्णसंज्ञा प्राप्नोति इति दोषः आरब्धः। तस्मिन् सन्दर्भे अस्माभिः किमुक्तं तत्र कस्यचन बाह्यप्रयत्नस्य भेदेपि सवर्णसंज्ञा भवति। तत्रैव शिण्ढि इत्यपि उदाहरणम् अस्माभिः स्वीकृतं। तत्र डकार ढकारयोः अल्पप्राण महाप्राण प्रयत्न भेदेपि सवर्णसंज्ञा स्वीकृता। एवमेव अत्र किमुच्यते आभ्यंतर प्रयत्न भेदेपि कुतः सवर्णसंज्ञा न भवति इति तत्र प्रश्नः आगतः। शकार छकारयोः कुतः सवर्णसंज्ञा न भवति? तत्र शकार छकारयोः स्थानसाम्यम् अस्ति। इचु यशानां तालु इति शकारस्य तालुस्थानं छकारस्यापि तालुस्थानम्। एवं बाह्यप्रयत्न साम्यमपि अस्ति।
खयां यमाः खयः कपौ विसर्ग शर एव च एते श्वासानुप्रदाना अघोषाश्च विवृण्वते कंठमन्येतु घोषा स्युः संवृता नादभागिनः इत्येवं रीत्या अत्र खयां यमाः खयः इत्युच्यते। खयः इत्युक्तौ वर्गस्य प्रथम द्वितीय वर्णौ अत्र छकारः तत्र अन्तर्गतः भवति। एवं खयां यमाः खयः कपौ विसर्गः शर एव च इति शरामपि तत्र एकः बाह्यप्रयत्नः उक्तः, सः कः इति अनन्तरं मया उच्यते। तत्र शरुषु मध्ये शकारः अन्तर्गतः। एते श्वासानुप्रदानाः श्वासप्रयत्नः समानः, अघोषाश्च अघोषप्रयत्नः समानः, विवृण्वते कंठं विवारप्रयत्नः समानः। एवञ्च शकार छकारयोः स्थानसाम्यमस्ति, बाह्यप्रयत्नसाम्यमप्यस्ति, परन्तु आभ्यन्तरप्रयत्नः एकः नास्ति अनयोः वर्णयोः। कथमित्युक्तौ तत्र किमुक्तं स्पृष्टं प्रयत्नं स्पर्शानाम् इत्युक्तं। कादयो मावसानाः स्पर्शाः। स्पर्शाक्षरेषु मध्ये छकारः अन्तर्गतः। एवञ्च तत्र स्पृष्टप्रयत्नः छकारस्य, शकारस्य कः आभ्यन्तरप्रयत्नः विवृतमूष्मणां स्वराणां च इति ऊष्माक्षरेषु मध्ये शकारः अन्तर्गतः इति कृत्वा विवृतप्रयत्नः। एवञ्च कस्यचन प्रयत्नस्य भेदेपि सवर्णसंज्ञा भवति इति यदा अस्माभिः अङ्गीकृतं तदा अनयोः अक्षरयोः आभ्यन्तरप्रयत्नभेदेपि कुतः सवर्णसंज्ञा न भवति इति प्रश्नः। तत्र एवमेव शकार ठकारयोः, तत्र शकार ठकारयोः ऋटुरषाणां मूर्धा इति मूर्धस्थान साम्यमस्ति, परन्तु पूर्ववदेव आभ्यन्तरप्रयत्नभेदः अस्ति। तयोः शकार ठकारयोः कुतः सवर्णसंज्ञा न भवति। एवमेव सकार थकारयोः कुतः सवर्णसंज्ञा न भवति इत्यपि प्रश्नः। तत्रापि लुतुलसानां दन्ताः इति सकार थकारयोः दन्तस्थानसाम्यम् अस्ति, पूर्ववदेव आभ्यन्तरप्रयत्नभेदः वर्तते, कुतः सवर्णसंज्ञा न भवति इति प्रश्नः अस्ति। अत्र समाधानतया किमुक्तं प्रयत्नमेव प्रयत्नः, अर्थात् प्रारम्भो यत्नस्य इति व्युत्पत्तिः नैवाश्रियते, तद्धितान्तमेव आस्यमिति अङ्गीक्रियते, परन्तु अयं विशेषः द्वन्द्वपक्षः नाश्रीयते इति। इदानीं शकार छकारयोः कुतः सवर्णसंज्ञा न भवति इति प्रश्नः आगतः। तत्र इदं मुख्यं समाधानम् अस्माभिः एकः विषयः स्मर्तव्यः। तुल्यास्य प्रयत्नम् इत्यत्र समासनिरूपणावसरे चत्वारः पक्षाः सम्भवन्ति इति उक्तं। तत्र प्रथमपक्षः द्वन्द्वगर्भबहुव्रीहिः। आस्यञ्च प्रयत्नश्च आस्यप्रयत्नं, तुल्यम् आस्यप्रयत्नं यस्य तत् तुल्यास्य प्रयत्नमिति द्वन्द्वगर्भबहुव्रीहिः। सः समासः इदानीं नाश्रीयते। यदि सः समासः आश्रीयेत तदानीम् आस्यमित्युक्तौ स्थानं, प्रयत्नः इत्युक्तौ यः कश्चन प्रयत्नः, तयोः साम्ये तत्र बहुव्रीहि समासपक्षे नाम द्वन्द्वगर्भबहुव्रीहि समासपक्षे कस्यचन आभ्यन्तरप्रयत्नस्य भेदेपि तत्र कुतः सवर्णसंज्ञा न भवति शकारछकारयोः इत्येवं रीत्या प्रश्नः आगतः। इदानीं तद्वारणार्थं सः पक्षः परित्यज्यते। इदानीं त्रयः पक्षाः अवशिष्टाः, तेषु पक्षेषु कथं दोषवारणम् इति मया इदानीं निरूप्यते। तत्र त्रिपदबहुव्रीहिः द्वितीयः पक्षः। तत्र समासः एवम् उच्यते, तुल्यः आस्ये प्रयत्नः येषान्ते तुल्यास्य प्रयत्नम् इति सौत्रत्वाद् एकवचनम् इति वक्तव्यम्। आस्यमित्युक्तौ स्थानम् इत्युक्तं किल, स्थानम् आस्यगतम्। एवञ्च आस्ये इत्युक्तौ स्थानगत आस्ये, स्थानविशिष्ट आस्ये प्रयत्नः येषान्ते इत्यर्थः आगतः। एवञ्च
स्थानविशिष्ट आस्ये मुखे यः प्रयत्नः इत्युक्तौ आभ्यन्तरप्रयत्न एव भवति। एवञ्च किमागतं स्थानम् आभ्यन्तरप्रयत्नश्च ययोः वर्णयोः तुल्यौ भवतः तयोः वर्णयोरेव परस्परं सवर्णसंज्ञा भवति इति अर्थः आगतः। एवञ्च इदानीं शकारछकारयोः सवर्णसंज्ञापत्तिः नास्ति। तत्र आस्ये मुखे प्रयत्नः इत्युक्तौ आभ्यन्तरप्रयत्नः तस्य सादृश्यं नास्ति। कुतः? इतः प्रागेव निरूपितं। तत्र छकारस्य स्पृष्टप्रयत्नः शकारस्य विवृतप्रयत्नः आभ्यन्तरप्रयत्न ऐक्यं नास्ति इति कृत्वा तत्र सवर्णसंज्ञा न प्रवर्तते। द्वितीयपक्षे दोषनिवारणम्। अथवा तुल्यास्य प्रयत्नम् इत्यत्र पूर्वतत्पुरुषः स्वीक्रियते ततो बहुव्रीहिः अङ्गीक्रियते। कथम् इत्युक्तौ तुल्यः आस्ये तुल्यास्यः तुल्यास्यः प्रयत्नः येषान्ते तुल्यास्य प्रयत्नम् इति। नाम कः अर्थः आगतः? आस्ये तुल्यः प्रयत्नः ययोस्तौ सवर्णसंज्ञौ भवतः इति। एवञ्च आस्ये स्थानविशिष्टे मुखे प्रयत्नः इत्युक्तौ आभ्यन्तरप्रयत्नः एव भवति। तादृश आभ्यन्तरप्रयत्नैक्ये एव सवर्णसंज्ञा भवति। शकारछकारयोः आभ्यन्तरप्रयत्नसाम्यं नास्ति। अतः तत्र सवर्णसंज्ञायाः आपत्तिः नास्ति। अनन्तरं परतत्पुरुषः ततो बहुव्रीहिः इति पक्षः स्वीक्रियते। इत्युक्तौ आस्ये प्रयत्नः आस्य प्रयत्नः तुल्यः आस्य प्रयत्नः येषान्ते तुल्यास्य प्रयत्नम्। अर्थस्तु स एव। आस्ये तुल्यः प्रयत्नः ययोः सदृशौ भवतः तयोः वर्णयोः परस्परं सवर्णसंज्ञा भवति इति पक्षः आगतः। एवञ्च अनयोः शकारछकारयोः बाह्यप्रयत्नसाम्येपि आभ्यन्तरप्रयत्नभेदात् परस्परं सवर्णसंज्ञा न भवति। एवञ्च शकारछकारयोः अथवा शकारठकारयोः अथवा सकारथकारयोः या सवर्णसंज्ञा आपादिता सा सवर्णसंज्ञा येषु त्रिषु पक्षेषु वारिता। अत्र एकः विशेषः वक्तव्यः। तत्र त्रिषु पक्षेषु प्रथमपक्षः त्रिपदबहुव्रीहिः। अत्र तुल्यः आस्ये प्रयत्नः येषां ते इति विग्रहः उक्तः किल। तत्र वस्तुतः अत्र का अरुचिः इत्युक्तौ प्रथमतः व्यधिकरणबहुव्रीहिः। अयं व्यधिकरणबहुव्रीहिः साधारणतया नाङ्गीक्रियते। अपि च अस्मिन्नपि व्यधिकरणबहुव्रीहौ आस्य शब्दः पूर्वं प्रयोक्तव्यः अस्ति। यतः सप्तमी विशेषणे बहुव्रीहौ इति सूत्रेण सप्तम्यन्तस्य आस्य शब्दस्य पूर्वं प्रयोगः आवश्यकः। यथा कंठे कालः इत्यत्र यथा कंठे इति सप्तम्यन्तस्य पूर्वं प्रयोगः एवमेव अत्रापि आस्य शब्दस्य पूर्वं प्रयोगः आवश्यकः। आस्यतुल्यप्रयत्नः अथवा आस्यतुल्यप्रयत्नम् इति समासेन भाव्यम्। अतः ताम् अरुचिं मनसि निधाय अनन्तरं त्रिषु पक्षेषु द्वितीयपक्षः स्वीकृतः। पूर्वतत्पुरुषः ततः बहुव्रीहिः इति। अत्रापि काचन अरुचिः अस्ति। कथं? तुल्यः आस्ये इति यदि तत्पुरुषः अङ्गीक्रियते पूर्वपदार्थप्रधान तत्पुरुषेण भाव्यम् अनेन। वस्तुतः तत्पुरुषः उत्तरपदार्थप्रधानः भवति। यदि तुल्यः आस्ये इत्युच्यते पूर्वप्रधान तत्पुरुषत्वं वक्तव्यम्, इयञ्च अगतिकगतिः। अतः अयमपि पक्षः परित्यक्तः। अन्ततः
चतुर्थपक्षः अथवा येषु त्रिषु पक्षेषु तृतीयपक्षः परतत्पुरुषः ततो बहुव्रीहिः इति। एवञ्च किम् आस्यप्रयत्नः बहुव्रीहिः उत्तरपदार्थप्रधानत्वम् अस्ति। ततः तुल्यः आस्यप्रयत्नः येषान्ते तुल्यास्य प्रयत्नमिति। एवञ्च अस्मिन् पक्षे तु कापि अरुचिः नास्ति। एवञ्च द्वन्द्वगर्भबहुव्रीहिः त्यक्तः एते त्रयः पक्षाः अङ्गीकृताः। येषु त्रिषु पक्षेषु कुत्रापि दोषः मुख्यतः शकारछकारयोः या सवर्णसंज्ञापत्तिः दत्ता सा वारिता। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रे तस्या इति वार्तिकं वक्तव्यम् इति इदानीं कश्चन विचारः प्रवर्तते। यो यस्य तुल्यास्य प्रयत्नः सः तस्य सवर्णसंज्ञः भवति इति वक्तव्यम् इति वार्तिकस्य अर्थः। तत्र तस्य इति वार्तिकस्य अनारम्भे अन्यस्य तुल्यास्य प्रयत्नः अन्यस्य सवर्णसंज्ञः स्यात् इति आपत्तिः। उदाहरणतया एकस्य तुल्यास्य प्रयत्नः अकारस्य तुल्यास्य प्रयत्नः आकारः भवति। अकार आकारयोः तुल्यास्य प्रयत्नत्वम् अस्ति। इकारेण साकं सवर्णसंज्ञा कुतो न भवति इति प्रश्नः। नाम अकारस्य तुल्यास्य प्रयत्नः यः आकारः तेनैव सवर्णसंज्ञा इति कथं वक्तुं शक्यते? अन्यवर्णैः सवर्णसंज्ञा कुतो न भवति, कुतः आपादयितुं न शक्यते इति। अतः तस्या इत्युक्तौ यो यस्य तुल्यास्य प्रयत्नः तस्यैव सवर्णसंज्ञा भवति इति आगतम्। एवञ्च इदानीम् अकारस्य आकारेण साकं तुल्यास्य प्रयत्नत्वं यदि वर्तते तर्हि तयोरेव सवर्णसंज्ञा भवति, न तु अन्यवर्णेन साकम् इति तस्या इति वार्तिकारम्भे प्रयोजनमिति तेषाम् आशयः। अत्र एतद्वार्तिकं निराकर्तुं पुनः अन्यद्वार्तिकम् आरब्धं तस्या वचनं वचनप्रामाण्यात् इति। तस्या इति वचनं नावश्यकं। कुतः? वचनप्रामाण्यात्। तत्र तुल्यास्य प्रयत्नं सवर्णमिति सूत्रारम्भ सामर्थ्यादेव अन्यस्य तुल्यास्य प्रयत्नः अन्यस्य सवर्णसंज्ञः न भवति इति अर्थः आगच्छति। अन्यथा अन्यस्य तुल्यास्य प्रयत्नः अन्यस्य सवर्णसंज्ञः यदि स्यात् तर्हि सूत्रं किमर्थं वक्तव्यं? तत्र सूत्रस्य आवश्यकता एव नास्ति। अतः सूत्रारम्भसामर्थ्यात् यो यस्य तुल्यास्य प्रयत्नः स तस्य सवर्णसंज्ञः भवति इत्यर्थः आगच्छति। तस्य इति वार्तिकं नावश्यकं। तस्या इति वार्तिकं प्रत्याख्यातुं वचनप्रामाण्यात् इति एकः हेतुः इतः प्राक् प्रदर्शितः। तस्या वचनं वचनप्रामाण्यात् इति वार्तिकम् आरब्धं। तत्रैव समाधानतया, नाम तस्येति वार्तिकं नारब्धव्यम् इत्यत्र समाधानं वक्तुम् अन्यद् वार्तिकम् इदानीं प्रस्तूयते सम्बन्धिशब्दैर्वा तुल्यम् इति। इदं सम्बन्धिशब्दैः तुल्यमिति। तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र तुल्यास्य प्रयत्नं सवर्णम् इति पदद्वयं सम्बन्धिशब्दद्वयम्। तत्र सम्बन्धिशब्दविषये एकः लौकिकदृष्टान्तः मया दीयते। मातरि वर्तितव्यं पितरि शुश्रूषितव्यम् इति व्यवहारः लोके अस्ति। मातरि सत्प्रवर्तना आवश्यकी इत्युक्तौ कस्य मातरि इति नोक्तं, परन्तु अर्धाल्लभ्यते स्वस्य मातरि इति। तत्र कः हेतुः? सम्बन्धिशब्दत्वात्। तत्र मातृशब्दः सम्बन्धिशब्दः इति कृत्वा सम्बन्धिशब्दत्वात् स्वस्यां मातरि इति अर्थः लभ्यते। एवं
पितरि शुश्रूषितव्यम् इत्युक्तौ कस्य पितरि इत्युक्तौ स्वस्मिन् पितरि शुश्रूषितव्यम् इति वक्तव्यम्। स्वस्मिन् पितरि इति अर्थः कथं लभ्यते? सम्बन्धिशब्दत्वादेव। एवमेव अत्रापि तुल्यास्य प्रयत्नं सवर्णम् इत्यत्रापि यत् यत्प्रति तुल्यास्य प्रयत्नं तत् तत्प्रत्येव सवर्णसंज्ञं भवति इत्यर्थः अर्थः लभ्यते एव सम्बन्धिशब्दत्वात्। अत्र प्रदीपेपि तुल्याय कन्या दातव्या इत्युक्तौ कः अर्थः? स्वकुलोत्पन्नाय इत्यर्थः लभ्यते, न तु अन्यकुलोत्पन्नाय इति। सम्बन्धिशब्दत्वमेव तत्र हेतुः, अतः तस्य इति वार्तिकं नारब्धव्यम् इत्यागतम्। तुल्यास्य प्रयत्नं सवर्णमिति सवर्णसंज्ञाविधायकसूत्रे किञ्चित् वार्तिकम् आरब्धव्यमिति इदानीं प्रस्तूयते। ऋकारलुकारयोः सवर्णविधिः इति वार्तिकम्। तत्र तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण ययोः वर्णयोः स्थानप्रयत्नसाम्यं भवति तयोरेव वर्णयोः परस्परं सवर्णसंज्ञा भवति इत्युक्तम्। तत्र ऋकारस्य ऋटुरषाणां मूर्धा इति मूर्धस्थानं, लुकारस्य लुतुलसानां दन्ताः इति दन्तस्थानम्। एवञ्च स्थानभेदः अस्ति। यद्यपि आभ्यन्तरप्रयत्नसाम्यमस्ति, तत्र विवृतमूष्मणां स्वराणां च इति सर्वेषां स्वराणां विवृतप्रयत्नस्य उक्तत्वात् आभ्यन्तरप्रयत्नसाम्येपि स्थानभेदः अस्ति। एवञ्च तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण सवर्णसंज्ञायाम् अप्राप्तायाम् इदं वार्तिकम् आरभ्यते ऋकारलुकारयोः सवर्णविधिः इति। किं प्रयोजनम् इत्युक्तौ उच्यते होतृ ऋकारः इत्यत्र अरुवर्णस्य अरुवर्णे परे अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे होतृकारः इति सवर्णदीर्घः भवति, रूपं सिद्ध्यति। एवमेव होतृ अलुकारः इत्यत्रापि सवर्णदीर्घः इष्टः। सवर्णदीर्घे किं भवति इति अनन्तरं वदामि, परन्तु सवर्णदीर्घस्तु इष्टः। अकसवर्णे दीर्घः इति सूत्रेण अकः सवर्णे अचि परे एव सवर्णदीर्घः उक्तः। अत्र अक् इत्युक्तौ अरुवर्णः, तस्य सवर्णवर्णः इत्युक्तौ अलुकारः न भवति। तयोः अरुकारलुकारयोः स्थानभेदात् तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण सवर्णसंज्ञायाः अप्राप्तेः। अतः सावर्ण्याभावे अरुकारलुकारयोः सावर्ण्याभावे अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घः न प्राप्नोति। यदि ऋकारलुकारयोः सवर्णविधिः इति वार्तिकम् आरभ्यते तदानीम् अत्रापि सवर्णदीर्घः सिद्धो भवति। सवर्णदीर्घः भवति इत्युक्तौ कः वर्णः भवति इत्युक्तौ अलुकारस्य दीर्घस्य अभावात् दीर्घ अरुवर्ण एव भवति, होतृकारः इत्येव रूपं भवति। एवञ्च होतृलुकारः इत्यत्र होतृकारः इति सवर्णदीर्घसिद्ध्यर्थम् अरुकारलुकारयोः सवर्णविधिः इति वार्तिकम् आरब्धव्यं। सवर्णविधेः इदं प्रयोजनम्, एकं प्रयोजनम्। अनन्तरं कश्चन पूर्वपक्षः क्रियते। मास्तु सवर्णसंज्ञा, अरुकार अलुकारयोः सवर्णसंज्ञायाः अभावेपि नास्ति दोषः, लक्ष्यसिद्धिर्भवत्येव। कुतः इत्युक्तौ सवर्णदीर्घत्वे ऋतिर्वावचनं लुतिलुवावचनम् इति वार्तिकद्वयं वर्तते। सवर्णसंज्ञा विधायक सूत्रे इदं वार्तिकम् आरब्धव्यमिति। ऋति ऋवावचनम् इति एकं वार्तिकम् अथवा प्रथमं वार्तिकम्। अकस्सवर्णे दीर्घः इति सूत्रात् अकः इति अनुवर्तते। एकः पूर्वपरयोः इत्यधिकारसूत्रं वर्तते। अकः अरुवर्णे परे वा
अरुवर्णः भवति इति। अरुवर्णाभावे अकसवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घ एव भवति। उदाहरणं मया दीयते होतृ अरुकारः। अनेन वार्तिकेन ऋतुर्वावचनम् इति वार्तिकेन अरुवर्णे होतृकारः इति रूपं भवति। इदम् अस्माभिः ज्ञातव्यम्। एकः विशेषः अत्र वर्तते। अनेन वार्तिकेन विधीयमानः अरुवर्णोऽपि दीर्घ एव कश्चन विलक्षणवर्णः इति अस्माभिः ज्ञातव्यम्। रेफद्वयविशिष्टः द्विमात्रः कश्चन विलक्षणवर्णः अयमपि दीर्घ एव होतृकारः इति रूपं भवति। एतस्य वार्तिकस्य अप्रवृत्तौ अकसवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे होतृकारः इति रूपं भवति। एवं लुतिलुवावचनम् इति अन्यद्वार्तिकम्। लुति अलुवर्णे परे अलुवर्णः भवति। अयमपि अलुवर्णः कश्चन विलक्षण अलुवर्णः लकारद्वय विशिष्टः। होतृ अलुकारः इति स्थिते अनेन वार्तिकेन पूर्वपरयोः अलुवर्णे होत्लुकारः इति रूपं भवति। वार्तिक अप्रवृत्तौ दीर्घे अनेनैव वार्तिकेन दीर्घे होतृकारः इति रूपं भवति। उभयत्र अयं विशेषः पुनरेकवारं मया उच्यते। इदम् आदेशतया विधीयमानं वर्णद्वयम् एकत्र रेफद्वयविशिष्टम् अपरत्र लकारद्वयविशिष्टं विलक्षणं मात्राद्वयविशिष्टं दीर्घरूपं विशेषतः ईषत् स्पृष्ट प्रयत्नं नाम ईषत् स्पृष्ट प्रयत्न विशिष्टम् इति अयं विशेषः अवश्यं मनसि ध्यातव्यः। एवञ्च किमागतं ऋतुर्वावचनं लुतिलुवावचनम् इति वार्तिकाभ्यामेव निर्वाहे ऋकारलुकारयोः सवर्णविधिः इति वार्तिकं नैव आरब्धव्यम् इति पूर्वपक्षः। एतावत्पर्यन्तं किमुक्तं ऋतुर्वावचनं लुतिलुवावचनम् इति वचनद्वयेनैव अलं सवर्णसंज्ञा नावश्यकी इति। इदानीं किमुच्यते ऋतुर्वावचनं लुतिलुवावचनम् इति वचनद्वयारम्भेऽपि ऋकारलुकारयोः सवर्णविधिः इति सावर्ण्यम् अवश्यं वक्तव्यमेव। अन्यथा किं भवति? द्वितीयं वार्तिकं किमस्ति? लुतिलुवावचनम् इत्यस्ति। लुति अलुवर्णे परे अकः विकल्पतया लुकारः भवति, दीर्घलुकारः अथवा विलक्षणः लकारद्वयविशिष्टः लुकारः भवति इत्यर्थः आगतः किल। तदानीं दधिलुकारः मधुलुकारः इत्यत्रापि लुतिलुवावचनम् इति वार्तिकेन दीर्घ अलुवर्णः प्राप्नोति। यत् कुतः? अक्कित्युक्तौ इकारः अस्ति दधिशब्दे, तस्य अलुवर्णः परः वर्तते, एवञ्च अत्रापि दीर्घलुवर्णः प्राप्नोति। अतः अवश्यं ऋलुवर्णयोः सवर्णसंज्ञा अवश्यं वक्तव्या। तदानीं किं भवति? लुतिलुवावचनं अथवा ऋतुर्वावचनं लुतिलुवावचनम् इत्यत्र उभयत्रापि सवर्णे इत्यनुवर्तते। एवञ्च अस्मिन् वार्तिके लुतिलुवावचनम् इत्यत्र सवर्णे इति यदा अनुवृत्तं सवर्णे अलुवर्णे परे इत्यर्थः आगतः। इकारस्य अलुवर्णः सवर्णः नास्ति इति कृत्वा अत्र दीर्घस्य प्रवृत्तिः न भवति। होतृलुकारः इत्यत्र तु ऋलुवर्णयोः सावर्ण्यकथनात् सवर्णाक्षरपरकत्वात् होतृलुकारः इत्यत्र तु दीर्घः अनेन वार्तिकेन
विलक्षणः अलुवर्णः दीर्घः भवति होतृकारः इति भवति। तदा प्रवृत्तिपक्षे सवर्णदीर्घे होतृकारः इत्यपि रूपं भवति। अतः वचनद्वयारम्भेऽपि अवश्यं सवर्णसंज्ञा आरब्धव्या। दधीलुकारः मधुलुकारः इति स्थले लुतिलुवावचनम् इति वार्तिकाप्रवृत्तये ऋकारलुकारयोः सवर्णसंज्ञा अवश्यं वक्तव्या इति एतावत्पर्यन्तम् उक्तं, परन्तु वस्तुतः नावश्यकम् इति इदानीं प्रतिपाद्यते। कथमित्युक्तौ ऋतिरुवावचनम् इत्यत्र ऋतः इति व्याख्यानं क्रियते। एवञ्च किमागतं ऋतः सवर्णे परे तथा वक्तुं शक्यते, बाधकं नास्ति, यतः अत्र तु क्लेशः नास्त्येव। ऋतः सवर्णे अकसवर्णे दीर्घः इत्यतः सवर्णे इत्यनुवृत्तावपि न दोषः। ऋतः सवर्णे परे वा ऋ भवति इति आगतम्। अनन्तरं लुतिलुवावचनम् इत्यत्रैव विशेषः। इदानीं क्लेशश्च आगतः, इदानीं सः क्लेशः वार्यते। इदानीं लुतिलुवावचनम् इत्यत्र ऋतिरुवावचनम् इत्यतः यत् परिणतं ऋतः इति तद् वर्तते। एवञ्च किमागतं ऋतः लुतिपरे वा लु इति विलक्षणम् अक्षरं भवति इत्यर्थः आगतः। एवञ्च इदानीं दधीलुकारः मधुलुकारः इत्यत्र ऋकारस्य अलुवर्णे परे एव अलुवर्णविधानात् अत्र पूर्वम् अलुवर्णस्य अभावात् लुतिलुवावचनमिति वार्तिकं न प्रवर्तते। अतः दधिलुकारः इत्यादौ वार्तिका प्रवृत्तये ऋकारलुकारयोः सवर्णसंज्ञा नावश्यकी। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रे ऋकारलुकारयोः सवर्णविधिः इति वार्तिकम् आरब्धव्यं वा उत ऋतिरुवावचनं लुतिलुवावचनम् इति वार्तिकद्वयम् आरब्धव्यं वा इति विचारः इदानीं प्रवर्तते। इदानीं किमुच्यते, एकेनैव सवर्णसंज्ञावचनेन अर्थात् ऋकारलुकारयोः सवर्णविधिः इति एकेन वचनेनैव यदा अभिमतः अर्थः सिद्ध्यति तदा कुतः वार्तिकद्वयम् आरब्धव्यं, ऋतिरुवावचनं लुतिलुवावचनम् इति गौरवं किल। अतः इदमेव सवर्णसंज्ञावचनम् अस्तु इति पुनः पूर्वपक्षः आगतः। एतदुपरि एका आशंका आगता, अवश्यं वार्तिकद्वयम् आरब्धव्यम् इति। अत्र अयं विशेषः मया इतः प्रागेव उक्तम्। इदं वर्णद्वयं विलक्षणम् ईषत्स्पृष्ट प्रयत्नकम्। तत्र साधारणतः ऋकारलुकारयोः विवृतमूष्मणां स्वराणां च इति विवृतप्रयत्नः उच्यते, परन्तु अनयोः ऋकारलुकारयोः रेफद्वय लद्वय विशिष्टयोः प्रयत्नस्तु ईषत्स्पृष्टप्रयत्नः। एवञ्च इदानीं किं भवति, अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण अण्प्रत्याहारान्तर्गत ऋकारलुकारौ कीदृशौ विवृतप्रयत्नौ। ताभ्यां ऋलुवर्णाभ्यां भिन्नप्रयत्नकौ अर्थात् ईषत्स्पृष्टप्रयत्नकौ एतौ ऋकारलुकारौ कथं गृह्येते। अतः ताभ्यां
प्रत्याहारान्तर्गत ऋलुवर्णाभ्याम् एतयोः ऋलुवर्णयोः विलक्षणयोः अग्रहणात् एतयोः अच्त्वं न भवति। अच्त्वाभाव प्रसंगः अच्त्वाभावे ऊकालोझ्रस्व दीर्घप्लुतः इति अनयोः दीर्घसंज्ञायाः प्रवृत्तिः नास्ति इति अयं दोषः भवति। सवर्णसंज्ञावचनमात्रेण अभिमतः अर्थः न सिद्ध्यति। अतः सवर्णसंज्ञावचनेनैव निर्वाहो भवति इति वक्तुं न शक्यते। वार्तिकद्वयारम्भे तु ऋतुर्वावचनं लुतुलुवावचनम् इति वार्तिकद्वयारम्भे तु न दोषः। तस्मिन्नपि पक्षे अनयोः ऋकारलुकारयोः विलक्षणयोः अच्त्वं वक्ष्यामि इति भाष्यकारेरुक्तं। यतः होतृकारः एवं होतृलुकारः इत्यत्रापि यदा दीर्घः कृतः होतृकारः इति तत्रापि प्लुते होतृकारः इति तत्रापि रूपम् इष्टम्। एवञ्च अनयोः विलक्षणयोः द्वयोरपि अक्षरयोः अच्त्वम् उच्यते इति कृत्वा अचः तस्य प्लुतः सिद्ध्यति, होतृकारः इति रूपमपि सिद्ध्यति। एवञ्च सवर्णसंज्ञावचनेन इष्टसिद्धिः न भवति किल इति पुनः पूर्वपक्षः आगतः। इदानीम् इदमत्र अस्माभिः आलोचनीयं। तत्र ऋकारलुकारयोः सवर्णविधिः इति सवर्णसंज्ञावचनपक्षे अनयोः विलक्षणयोः ऋकारलुकारयोः दीर्घयोः अच्त्वं वक्ष्यामि इति भाष्योक्तेः अच्त्वसिद्धिः। यद्यपि ग्रहणकशास्त्रेण इष्टसिद्धिः न भवति तथापि अच्त्वं वक्ष्यामि इत्युक्तेः यः दोषः उक्तः सः दोषः वार्यते। वार्तिकद्वयारम्भेऽपि अवश्यं अच्त्वं वक्तव्यमेव। तस्य विलक्षणस्य अलुवर्णस्य प्लुतसिद्ध्यर्थम् अच्त्वं वक्ष्यामि इत्युक्तेः होतृकारः इति रूपसिद्धिः भवति। अतः अस्मिन्नपि पक्षे नाम वार्तिकद्वयारम्भेऽपि अनयोः ऋलुवर्णयोः विलक्षणयोः अच्त्वम् अवश्यं वक्तव्यम्। उक्तञ्च भाष्यकारैः अच्त्वं वक्ष्यामि इति। एवञ्च एकेनैव सवर्णसंज्ञावचनेन सिद्धौ किं पुनरत्र ज्यायः इति भाष्यकारैः पृच्छ्यते। तत्र एकेनैव सवर्णसंज्ञावचनेन इष्टसिद्धौ कुतः वार्तिकद्वयम् आरब्धव्यम् इति। गौरवात् इत्यपि तत्र हेतुः वार्तिकद्वय अनारम्भे। एवञ्च पक्षद्वयेपि सवर्णसंज्ञावचनपक्षेऽपि ऋकारलुकारयोः अच्त्वं वक्तव्यं, वार्तिकद्वयारम्भेऽपि ऋकारलुकारयोः अच्त्वं वक्तव्यम्। अनयोः कयोः पुनरेकवारं वदामि, ईषत्स्पृष्टप्रयत्नकयोः अनयोः ऋकारलुकारयोः अवश्यम् अच्त्वं वक्तव्यम्। अतः पक्षद्वयेऽपि इदं समानमिति कृत्वा लाघवात् सवर्णसंज्ञावचनमेव वरम् इति आगतम्। एतावत्पर्यन्तं ऋकारलुकारयोः सवर्णसंज्ञा वक्तव्या वा उत ऋतिर्वावचनं लुतिर्वावचनम् इति वार्तिकद्वयम् आरब्धव्यं वा इति प्रसंगे आगते लाघवात् सवर्णसंज्ञावचनमेव ज्यायः इत्युक्तं। यतः ईषत्स्पृष्ट प्रयत्नस्य अस्य
ऋकारलुकारद्वयस्य दीर्घत्वञ्च सिद्धं भवति। कथम् अच्तमं वक्ष्यामि इति भाष्योक्तेः तस्य अच्त्वात् ग्रहणकशास्त्र अप्रवृत्तावपि अच्त्वात् ऊकालोझ्रस्व दीर्घप्लुतः इति दीर्घसंज्ञा सिद्धा भवति, दीर्घत्वं चैव हि सिद्धं भवति इत्युक्तम्। अतः सवर्णसंज्ञावचनमेव लाघवात् ज्यायः इति आगतम्। अपि च अन्यत् प्रयोजनं वर्तते सवर्णसंज्ञायाम्। एवं ऋकारग्रहणे लुकारग्रहणं सन्निहितं भवति इत्युक्तं भाष्ये। तत्र ऋत्यकः इति प्रयोजनं भवति। पदान्तस्य अकः ऋतिपरे ह्रस्वः प्रकृतिभावश्च विहितौ। खट्वा ऋष्यः इत्यत्र ऋत्यकः इति सूत्रेण ह्रस्व प्रकृतिभावौ भवतः खट्व ऋष्यः इति रूपं भवति। एवमेव खट्वा लुकारः इत्यत्रापि लुकारे परे ह्रस्व प्रकृतिभावौ इष्टौ। तादृश इष्टसिद्धिः कदा भवति? ऋकारलुकारयोः सावर्ण्ये सद्भावे एव। एवञ्च यथा खट्व ऋष्यः इति रूपं भवति, एवमेव खट्व लुकारः इत्यपि रूपं भवति। एवमेव वासुप्यापिशलेः इति सूत्रेण अवर्णान्ताद् उपसर्गात् ऋकारादौ सुब्धातौ परे वा वृद्धिः विहिता। उप ऋकारीयति इत्यत्र अनेन सूत्रेण विकल्पेन वृद्धौ उपार्कारीयति इति रूपं भवति। वृद्ध्यभावपक्षे गुणे उपर्कारीयति इति रूपं भवति। एवमेव उपालुकारीयति इत्यत्रापि वृद्धिः इष्टा। परन्तु ऋलुवर्णयोः सावर्ण्यस्य अभावे अनेन सूत्रेण वृद्धिः न प्रवर्तते। ऋतुरिवावचनं लुतिलिवावचनम् इति वचनद्वयमात्रेण अत्र निर्वाहो न भवति। ऋकारलुकारयोः सावर्ण्ये सद्भावे एव उपालुकारीयति इत्यत्रापि वैकल्पिकवृद्धिः प्रवर्तते। ऋकारादौ सुब्धातौ परे विहिता वृद्धिः लुकारादौ सुब्धातौ परे अपि प्रवर्तते। उपालुकारीयति इत्यत्र उपाल्कारीयति इत्येकं रूपं, वृद्ध्यभावपक्षे उपल्कारीयति इत्यपि रूपम्। एवञ्च इदमपि प्रयोजनं सवर्णसंज्ञायाः अङ्गीकारे। इदानीम् अयं सिद्धान्तपक्षः अस्माभिः अङ्गीकृतः। ऋकारलुकारयोः सवर्णविधिः इति वार्तिकम् अङ्गीकर्तव्यम् इति। अर्थात् ऋकारलुकारयोः सवर्णसंज्ञा अवश्यं वक्तव्या। ऋतुरिवावचनं लुतुलिवावचनम् इति वार्तिकद्वयं नावश्यकं, प्रत्याख्यातं तत्। यदा ऋकारलुकारयोः सवर्णसंज्ञा अङ्गीक्रियते तदा एकः दोषः प्रसज्यते, उरण् रपरः इत्यत्र। अरुवर्णस्य स्थाने यः अण् सः रपरस्सन्नेव प्रवर्तते इति सूत्रस्य अर्थः। कृष्णऋद्धिः इत्यत्र आद्गुणः इति सूत्रेण गुणे अकारे उरण् रपरः इति प्रकृतसूत्रेण रपरत्वे कृष्णर्थिः इति रूपं भवति। इदानीं तवा प्लस् लुकारः इत्यत्रापि आद्गुणः इति सूत्रेण गुणः भवति। परन्तु उरण् रपरः इत्यत्र उः इत्युक्तौ अरुवर्णस्य इत्यर्थः। ऋ शब्दस्य षष्ठी एकवचने उः इति रूपम्।
इदानीं ऋळुवर्णयोः सावर्ण्ये ऋकारस्य अण् यथा रपरः भवति एवम् अलुकारस्य प्रवर्तमानः आदेशतया प्रवर्तमानः अण्णपि रपरः सन् प्रवर्तेत तवालुकारः इत्यत्रापि अर् प्रवर्तेत इति कुतः दोषः नास्ति इति एकः प्रश्नः। तत्र इदं समाधानं लुकारस्य लपरत्वं वक्ष्यामि इति भाष्यं। लुकारः लपरः सन् प्रवर्तते, लुकारस्य स्थाने यः अण् सः लपरः सन् प्रवर्तते इत्युक्तौ अल् आदेशः भवति इत्यागतम्। अतः तवालुकारः इत्यत्र नास्ति दोषः। एतदुपरि पुनः सवर्णसंज्ञापक्षे एकः दोषः अस्ति रसाभ्यां नोणः समानपदे इत्यत्र। रसाभ्यां परस्य नकारस्य नकारः आदेशः भवति यदि समानपदे तौ वर्णौ वर्तेते। अनन्तरम् अट्कुप्वाङ्नुं व्यवायेपि इति कैश्चिद् वर्णैः व्यवायोऽपि स्वीकृतः। तस्मिन् सूत्रे रसाभ्यान्नोणः समानपदे इति सूत्रे रुवर्णान्नस्यणत्वं वाच्यमिति वार्तिकम् आरब्धं वार्तिककारैः। मातॄणां पितॄणाम् इत्यत्र वार्तिककारस्य अयम् अभिप्रायः रेफसत्वे एव णत्वं विहितम्, अत्र अरुवर्णः अस्ति, रेफः नास्ति, अतः रुवर्णान्नस्य णत्वं वाच्यमिति वार्तिकेन णत्वे मातॄणां पितॄणाम् इत्यादि रूपाणि भवन्ति। यदा रुवर्णान्नस्य णत्वं वाच्यमिति वार्तिकम् अङ्गीकृतं तदा क्लुप्यमानं पश्य इत्यत्र अलुवर्णसद्भावे नकारस्य णत्वं कुतो न भवति इति प्रश्नः अस्ति। रुवर्णान्नस्य णत्वं वाच्यमिति वार्तिकेनैव णत्वं प्रवर्तेत किल इति। अत्रेदं समाधानं। वस्तुतः इदम् आलोचयन्तु। प्रक्लुप्यमानं पश्य इत्यत्र कुतः णत्वं न प्रवर्तते? कृत्यचः इति सूत्रेण तत्र णत्वं कुतः न प्रवर्तते इत्युक्तौ तत्र समाधानम् अस्माभिः किमुक्तं? चुटुतुल शर्व्यवायेन इति। चु टु तु ल शर् एतैः व्यवाये णत्वं न भवति। इदानीं लकारेण णत्वं निषिद्धं किल? अलुवर्णगतः यः लकारः तेन व्यवधानात् प्रक्लुप्यमानं पश्य इत्यत्र णत्वं न भवति। वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते। तत्र कश्चन स्वतन्त्रः लकारः अस्ति, अलुवर्णगतः एकः लकारः अस्ति। अयं तु वर्णैकदेशः। अयं वर्णैकदेशः लकारोऽपि स्वतन्त्र लकाररूपवर्णग्रहणेन गृह्यते। अतः चुटुतुलशर्व्यवायेन इति निषेधात् प्रक्लुप्यमानं पश्य इत्यत्र णत्वं न भवति इति अस्माभिरुच्यते। एवमेव क्लुप्यमानम् इत्यत्रापि अलुवर्णसद्भावेपि चुटुतुलशर्व्यवायेन इति निषेधात् रुवर्णान्नस्य णत्वं वाच्यमिति वार्तिकं न प्रवर्तते, णत्वं न भवति। अतः न कोऽपि दोषः। अतः ऋकारलुकारयोः सवर्णसंज्ञायां सर्वम् अभिमतं सिद्धं भवति। निर्दुष्टः अयं पक्षः।